तं वा एतं दशहोतकुं सन्तौ दशहोतेत्याचक्षते परोक्षेण परोक्षप्रिया इव हि देवाः आत्मन्नात्मन्नित्यामन्त्रयता तं वा एतं सप्तहोतकुं सन्तौ सप्तहोतेत्याचक्षते परोक्षेण त्याजस्व सवेतु ते विश्वतस्तोमवृष्णियो भवावाचस्य सङ्गधे सत्यो जातं प्रपद्यामि सत्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्वमा भवोद्भवाय नमः क्षीरेण स्नपयामि तद्विक्रावन्नो अकारशमुधिष्णो रश्वस्य वाजिनः नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः ध्यास्तपयामि शुक्रमसिज्योतिरसि तेजोऽसि देवो वत्सवितोत्पुनात्मच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः घोरेभ्योऽथ घोरेभ्यः मधुमान्नो वनस्पतिर्मधुमागुमस्तु सूर्याद्भिर्गावो भवन्तु नः तत्पुरुषाय विद्महे महादेवाय धीमहि रुद्रः प्रचोदयात् मधुना स्नपयामि माधुः पवस्व दिव्याय जन्मने स्वादुरिन्द्राय सुहवीतु नाम्ने माधुरमित्राय वरुणाय वायवे बृहस्पतये मधुमागुम् अदाभ्यः ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो ॐ शर्करा शर्करया स्नपयामि याः फलिनीर्या अफला अपुष्पायाश्च पुष्पिणीः बृहस्पतिप्रचोदास्तानो मुञ्चन्त्वगुंहसः भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्रारङ्गैस्तुष्टुवागुंसस्तनूभिः यशेम देवहितैर्यदायुः न इन्द्रो वृद्धश्रवाः हस्तिनः पूषा विश्ववेदाः हस्तिनस्तार्क्ष्यो अरिष्टनेमिः स्वस्तिनो बृहस्पतिर्दधातु शान्तिः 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 भूमिरापो नलो निलो नभः चत्वारि वाक्पदानि गुणत्रयातीतः अवस्थात्रयातीतः देहत्रयातीतः कालत्रयातीतः मूलाधारस्थितोऽसि नित्यो समेधावान् भवति यो मोदकसहस्रेण यजति समाञ्छितफलमवाप्नोति यस्याच्च समिद्भिर्यजति स सर्वं लभते स सर्वं लभते अष्टौ ब्राह्मणान् सम्यग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहेव आरत्यां प्रतिमासन्निधौ वाजप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते केचो भयागतः रावो हजग्निरे तस्मात् जाता अजावयः पुरुषं जलधुः धाव्यकल्पयन् किवच्यकौ बाहुरूपादावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरो तदस्य यद्वैश्यः शूद्रो अजायत चन्द्रमा मनसो जाता सूर्यो अजायत खादिन्द्रश्चाग्निश्च वायुर्दायत आभ्य आसीदन्तरिक्षो कृष्णोद्यौ समवर्तत भूमिर्दशश्रोत्रादो लोकागु अकल्पयन् वेदाहमेतं पुरुषं महान्तो आदित्यवर्णन्तमतस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते धाता पुरस्ताद्यमुदा जहारा चक्रः प्रविद्वान् प्रदिशश्चतस्रः तमेवं विद्वान् अमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः स्वजन्ते यत्र पूर्वे साध्याः सन्ति देवाः नारायणाय विद्महे वासुदेवाय धीमहि
प्रचोदयात् हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मम वः तां आवह जातवेदो लक्ष्मीमनपगामिनी हेयं पुरुषाणः यस्य प्रयतो भूत्वा जुजादाज्यमन्वओ यः पञ्चरथश्रन्त श्रीकामश्च ततञ्च वे महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि नन्नो लक्ष्मी प्रचोदया उतैनं गोपादृशन्नदृशन्नुदहार्यः उतैनं विश्वाभूतानि सदृष्टो मृडयाति नः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्त्वानो अन्तेभ्यो करन्नमः तमुञ्च धन्वनस्त्वमुभयोरार्त्नियोर्जाम् कालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय विशिष्टेभ्यो निषादेभ्यश्च वो नमो नम इषकृभ्यो धन्वकृभ्यश्च वो नमो नमो मृगयेभ्यश्वनेभ्यश्च वो नमो नभश्वभ्यश्वमदिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च विशिष्टाय च नमो मेढुष्टवाय च शुभते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयते च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नम आशवे च च नमः शीघ्रयाय च शीभ्याय च नम ऊर्व्याय च वत्सन्याय च नमः स्रोतस्याय च द्वीप्याय च आत्याय च रेष्म्याय च नमो वास्तव्याय च वास्तवाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो अन्त्रे च अनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च वयो भवे च नमः शङ्कराय च वयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कौल्याय च नमः पार्याय च वार्याय च नमः तरणाय चोत्तरणाय च आधार्याय च लाद्याय च भक्षिष्ठ्याय च भेन्याय च सिकत्याय च प्रभाक्याय च नम हिरण्याय च प्रबध्याय च नमः किगुंशिलाय च क्षयनाय च नमः कपर्तिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्काय च हृद्याय च नमो लोप्याय चोलप्याय च नम ऊर्व्याय च सूर्म्याय च नमः पर्ण्याय च पन्नछद्याय च नमो गुरमानाय चाभिघ्नते च नमः आखिदते च प्रखिदते च नमो वह्किर्गेभ्यो देवानागुं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नम आनर्हतेभ्यो नम आविवत्केभ्यः द्रापे अन्धसस्पदे दरिद्रं नीललोहिता मुदाकरार्थमोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् येषां पुरुषाणाम् येषां पशूनां माभेर्मारोमो येषां किञ्चना भवतो याते रुद्रशिवा तनो शिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागो रुद्राय तमसे कपर्दिने क्षयद्वीराय प्रभरामहे मतिं यथा नश्यमसद्विपदे चतुष्पदे विश्वं पुष्टङ्गामे अस्मिन्ननातुरौ वीरान्मानो रुद्रभावितो वधीरः विश्वन्तो नमसा विधेमते
आरात्ते गोभ्य उत पूरुषिघ्रे क्षयद्वीराय सुम्नमस्मेते अस्तु ये वृक्षेषु दुष्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासः कपर्दिनः ये अन्येषु विविध्यन्ति वात्रेषु पिबतो जनानो ये पथां पथिरक्षय ऐलमृदायुधः ये ते सहस्रमयितं वाजा मृत्यो मर्त्याय हन्तवे तार्युक्तस्य वाजया सर्वानवयजामहे मृत्यवे स्वाहा प्राणानां गन्धिरसरुद्रो मा विशान्तकः शञ्च मे भजश्च मे प्रियञ्च मे नुगावश्च मे गावश्च मे नोमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे त्रिविणञ्च मे यनश्च मे सविता च भ इन्द्रश्च मे सरस्वती च भ इन्द्रश्च मे पूषा च भ इन्द्रश्च मे बृहस्पतिश्च भ इन्द्रश्च मे मित्रश्च भ इन्द्रश्च मे वरुणश्च भ इन्द्रश्च मे त्वष्टा च भ इन्द्रश्च मे धाता च भ इन्द्रश्च मे विष्णुश्च इन्द्रश्च मे अश्विनौ च भ इन्द्रश्च मे वरुदश्च भ इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च भ इन्द्रश्च मे अन्तरिक्षं च भ इन्द्रश्च उश्च मे शक्वरीरङ्गुलयोदिशश्च यज्ञेन कल्पन्तामृच्च मे सामर्भाश्च मे वत्साश्च मे त्रविश्च मे त्रवी च मे दित्यवाच्च मे दित्यौ हि च मे पञ्चाविश्च मे पञ्चा त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्यौ हि च मे पष्ठवाच्च मे पष्ठौ हि च म उक्षा च मे वचा च वर्षवच्च मे वेहच्च मे नृत्वान् धेनुश्च म आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतामपानो यज्ञेन कल्पतां ज्ञानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां श्रोत्रयज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाक् यज्ञेन कल्पतां आत्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पताम् ॐ च मे वारच्च प्रथमश्च विजश्च करोच्च धवच्च मूर्धाजव्यत्यजश्चाल्त्याजरश्चाल्त्यच्च भुवनश्च भुवनश्चाधिपतिश्च निश्ये मधुज निश्ये मधुवक्ष्या विमधुपदित्या विमधु नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि ओम शांति शांति शांतिः तस्मा अहमिदमुपस्तरणमुपस्तृण उपस्तरणं मे प्रजाये पशूनां भूयादुपस्तरणमहो प्रजाये पशूनां भूयासं प्राणापानो मृत्योर्वापानं ततो नो धेहि जीवसे ततो नो धेहि भेषजौ ततो नो मह आवहवात आवातु भेषजौ शम्भोर्वयो भूर्णो हृदय प्रणआयो गौजितार्जतो इन्द्रस्य गोजितं त्वा प्रपद्ये स गुप्ताश्वः सहजन्मे अस्ति तेन भो प्रपद्ये भुव प्रपद्ये सुभ प्रपद्ये भूर्भुवस्वभ प्रपद्ये वायुं प्रपद्ये प्राणापानो मृत्योर्मापातं प्राणापानो मामाजिष्टं मयि मेधा मयि प्रजा मयि अग्निस्तेजो दधातु मयि मेधा मयि प्रजा मयीन्द्र इन्द्रियं दधातु मयि मेधा मयि प्रजा मयि सूर्योऽभ्राजो दधातु युभिरक्तभिः परिपातभस्मानरिष्टेभिरश्विना सौभगेभिः अबद्धान्तमोर्नुहि पूर्तिचक्षुरमुग्धस्मान्निधयेव बद्धान् यो वश्यवतमोरसस्तस्य भादयते हनः उषतीरिव मातरः तस्मारङ्गमामभोजस्य क्षयाय जिन्वता आपो जनयथा जनः शान्तिरादित्यश्चान्तिरापश्चान्तिर्नक्षत्राणि शान्तिरापश्चान्तिरोषधयश्चान्तिर्वनस्पतयश्चान्तिर्गो शान्तिरजा शान्तिरश्वश्चान्तिर्गोषुणवामशरदश्यतं ब्रह्मवाव शरदश्यतमजीत्याव शरदश्यतं जोक्तसौर्यन्द्रुजे य उदगान्व अतोर्णवात् विप्राजवारत्सनिरत्यवद्यात्समावृताक्षत्सौर्यो विपश्चिन्मनसा पुनादो ब्रह्मणश्चोतन्यथ ब्रह्मण आनेस्तो ब्रह्मण आवपनमसि धारितेयं पृथिवी उदग्नेदिष्ट प्रत्यातरुष्वन्यमित्रागो ओषधात्तिग्महेते यो नो अरातिगो समिधान चक्रे नीचातं दक्षत सन्नशुष्को
ऊर्ध्वोभव प्रतिविद्याद्यस्पदा विष्कृणस्वदैव्याज्ञे अवत्तिरामगजातजोराञ्जामिमजामिं प्रवृणे इदत्रोणो सते जानाति सुमतय्य विश्वजयीवते ब्रह्मणे गातुमैरत विश्वान्यत्मे दुदिनानि रायोद्युम्नान्यर्यो विदुरो अभिद्योत ये वायवस्तद्रियञ्चो निषद्याग्ने तव नः पान्त्वमूरा ये वायवो मामते यन्ते अग्ने पश्यन्तो अन्धं दुरितादरक्षन् ररक्षतान् सुकृतो विश्ववेदादिप्सन्त इद्रिपवो नाह देभुः विचारो अग्निकदुस्तनो दिवानोदिहरिपातनतो विद्योतिजा बृहदाभात्यग्निराविरविश्वानि कृणुते महित्वा यवोति यवयास्मद्देशो यवैरछन्दतावभाडो बलगः किमत्र भद्रं तन्नो दा विराडति तपत्नः सम्राडति भ्रातृव्याराडत्यभिमातिहा विश्वाराडति विश्वा देवीः पर्जन्यसूवरीः पुत्रवत्त्वाय वेदुता अपाश्लिष्टिमपारक्षः अपाष्टुष्टिमपारघो अपाघ्रामपचावर्त्यो अपदेवीरितो हिता वज्रं देवीरजीताविश्च भुवनं देवसूमरीः आदित्यानितिं देवीम् अक्षय्यास्यन्दते यथा तान्नद्योऽपि समायन्ति सोरुस्सती न निवर्तते एवं नानासमुत्थानाः आङ्के चाद्गनं नास्ति ऋभूणां तन्निबोधता कनकाभानिवासागुंसि अहतानि निबोधता अन्नवश्नीतवृक्ष्मीता अहं वो जीवनप्रदः तैलदेवो न मर्त्यः न राजा वरुणो विभुः नाग्निरेन्द्रो न पवमानः मातृखच्चन विद्यते न चक्षुः प्रतिदृश्यते अन्योन्यन्तु न हिग्स्रातः सदस्तद्देवलक्षणो लोहितोष्णिशारशीर्ष्टिः सूर्यस्योदयनं प्रति दिग्मेशवायुधा संशियानाभिप्रयन्तु नरो अग्निरूपाः अग्निर्भवन्योत्विषितस्वर्णरत्नमणिमण्डपमध्ये चिन्तयेत् सकललोकधरित्रीम् श्यामां विचित्रां नवरत्नभूषितां चतुर्भुजां तुङ्गपयोधरान्विताम् चित्तं च चित्तिश्चाकूतं चाकूतिश्चाधीतं चाधीतिश्च विज्ञातं च विज्ञानं च नाम चक्रतुश्च दर्शश्च पूर्णमासश्च तेयं विस्मोयश्च रोद्वेष्टितं वोजम्भे ददामि अघोरेभ्यो घोरघोरतरेभ्यः मानो इगोसेज्जातवेदो गावच्चं पुरुषं जगत् अविभ्रदग्नागहि श्रिया मा परिपातया गणेश भगवान् की जय मुदाकरात्मोदकं सदा विमुक्तिसाधकं कलाधरावतं सतं विलासिलोकरक्षकम् इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुतागुंशर्ध उग्रो महामनसां भुवनस्य वानां घोषो देवान् जयतामुदस्थात् अस्माकमिन्द्रः समृतेषु ध्वजेष्वस्माकय्यायजभस्ताजयन्तो अस्माकं वीरा उत्तरे भवन्त्वस्मानुदेवा अवताहवेषु उद्धर्षयमघवन्नायुधान्युच्छत्वनां मामकानां महागूंसी निर्मा अपामायतनो आयतनवान् भवति यो अग्निरायतनं वेद आयतनवान् भवति आपो वा अग्निरायतनो आयतनवान् भवति एवं यो वेदानो स्मरः प्रोक्तो वेदान्तेज प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परस्य महेश्वरः भगवत् श्रीलक्ष्मीगणाधिपतिदेवताभ्यो नमः
రకరకాలైనటువంటి బాధల చేత బాధపడుతూ ఉన్నటువంటి వ్యక్తులకు అమావాస్య ఆదివారంతో కూడినటువంటి అమావాస్య రోజున గణపతి ఆరాధన చాలా విశేషమైనది. ఆ పాపకర్మాలన్నీ కూడా నశించేటందుకు మహత్తరమైనటువంటి ఫలం సంప్రాప్తిస్తుంది. అట్లీస్ట్ ఆ గణపతి ఆరాధనలో ఈ రాజోపచార పూజల్లో పాల్గొన్నా సరే విశేషమైనటువంటి ఫలం సంప్రాప్తిస్తుంది. కాబట్టి రాజోపచార పూజలను శ్రద్ధగా మనస్సు లగ్నం చేస్తూ వినండి. ఓం స్వస్తి అస్య దేవదేవోత్తమ దేవతా సార్వభౌమ శ్రీమదఖిలాండకోటి బ్రహ్మాండ నాయక మరగత శ్రీలక్ష్మీ గణపతి సంపూర్ణానుగ్రహ కటాక్ష సిద్ధ్యర్థ ఋగ్వేద ప్రియే ఋగ్వేద సేవామవధారయ. ఓం అగ్నాయాహి వీతయే గృహాణో హవ్యధాతయే నిహోదాదత్సి బర్హిషి. ఓం ఏతత్సామగాయన్నాస్తే ఊహా అహమన్నమహమన్నమహమన్నో అహమన్నాదో అహమన్నాదో అహమన్నాదః అహగ్శ్లోకగతః గ్శ్లోకగతః గ్శ్లోకగత అహమస్త ప్రథమజాయదాస్య పూర్వం దేవేభ్యో అమృతస్య భాయి యో మా దదాతి స దేవమా వాహ అహమన్నమన్న వదంతమాస్మి అహం విశ్వభువనమధ్యభవా సువర్ణ జ్యోతి య ఏవం వేద ఇత్యుపనిషతో. ఓం ఓం శన్నో దేవీరభిష్టాయ ఆపో భవంతు పీతయే శ్రేయోరభిస్రావంతు నః. ఓం బ్రాహ్మణే అమృతగోహితో ఏన దేవాః పవిత్రేణ ఆత్మానం పునతే సదా తేన సహస్రధారేణ పావమాన్యః పునంతు వా ప్రాజాపత్యో పవిత్రో శతోద్యామో హిరణ్మయో తేన బ్రహ్మవిదో భయో పూతం బ్రహ్మ పునీమహే ఇంద్రస్సు నీతి సహమా పునాతో సోమస్మస్త్యావృణః సమీక్ష్య యమో రాజా ప్రవృణాభిః పునాతు మా జాతవేదా మూర్జయంత్యా పునాతు. స్వస్తి. ఓం యశ్చందసా వృషభో విశ్వరూపః ఛందోభ్యోऽధ్యమృతాత్ సంబభూవ సవేంద్ర మేధయా స్పృణోతు అమృతస్య దేవధారణో భూయాసో శరీరం మే విదర్శనో జిహ్వా మే మధుమత్తమా కర్ణాభ్యాం భూరి విశ్రవ బ్రహ్మా కోశోసి మేధయా పీతా శృతం మే గోపాయ ఆవహంతి వితల బాణా కుర్బాణా చీరమాత్మన వాసాగో శివ భగావశ్చ అన్నపానే చ సర్వదా తతో మే శ్రియమావహ లోమశాం పశుభిः సహ స్వాహా
आवायन्तो ब्रह्मचारिणः स्वाहा विवायन्तो ब्रह्मचारिणः स्वाहा प्रवायन्तो ब्रह्मचारिणः स्वाहा दवायन्तो ब्रह्मचारिणः स्वाहा शवायन्तो ब्रह्मचारिणः स्वाहा यशोजने सानि स्वाहा श्रेयानुपस्य सोऽसानि स्वाहा तन्वा भग प्रविशानि स्वाहा सवा भग प्रविश स्वाहा तस्मिन् सहस्रशाखे निभगाहं त्वयिवृजे स्वाहा यथा भप्रवतायन्ति यथा मासार्जरम् एवं मां ब्रह्मचारिणः धातायन्तो सर्वतः स्वाहा प्रतिवेशोऽसि प्रभाभाहि प्रभावद्य स्वाहा ॐ स्वस्ति अनिमां महिमां गरिमां लघिमां घनताप्तिसुकामवरेशवशान् निरतः प्रदमक्षयमङ्गलदं प्रणमामि निरन्तरविघ्नहरम् जननी जनकात्मविनोदकरं जनता हृदयान्तरतापहरम् जगदाहृदयकारमीप्सितं प्रणमामि निरन्तरविघ्नहरम् वरबाल्यसुकेलनभाग्यकरं स्थिरयौवनसौख्यविलासकरम् घनवृद्धमनोहरशान्तिकरं प्रणमामि निरन्तरविघ्नहरम् निगमागमलौकिकशास्त्रनिधिप्रतदानचनं गुणगम्यमनिम् आशास्ते यजमानोऽसौ आजुराजास्ते सुप्रजात्ववाजास्ते सजातवनस्यावाजास्ते उत्तरान् देवयज्ञावाजास्ते क्रियन्ते अहर्निशं मया दासोऽयमिति मां मत्वा क्षमस्व गणाधिपा गणाधिकी जय मुदाकरात्मोदकं सदा विमुक्तिसाधकं कलाधरावतं सकं विलासिलोक